कैमरा वीडियो दिवेशादे चक्षुरागतः इत्रो तो నాకు మంచిగా వచ్చింది అడగాను గర్జున్ నకుమ గేయ నకుమ ये संभायवस्तः देवो वै वस्यैतः प्राप्येत्रादेः शास्त्रे ऋषः पुरुषादे शास्त्रा आक्षास्शास्त्रभावनः स्वभोगम्यस्तारत्वः अत्क निष्ठन्दशान् गुणं पुरुषः एवेदिकं कर्म यद्भोगादेव्यत्तभव्यप्रदः मुदत्तमयः मद्वेव्रजः मद्धारां तमसो जातः यत्यादे चक्षमे क्रियधादे निशमेधम् अग्निं पूरकं हृणीमः होतारं जातवेदसः ये स्वाहा पायवस्त्रादे प्रोजा इन्द्रस्याग्रमो देवानां प्रवदेः चंद्रां प्रभासाम् आं प्रजां नयामसे आदित्यो पूर्वः ओयोर्वः उत्तरदिग्भागे जिह्वानां ब्रह्मणः सकादो सुधां प्राचीनां प्रजयन्तेः यो वैदिकः यो देवेभ्यः आदपदयः देवानां पुरोहितः पूर्वो यो दिग्भागे ब्रह्मणः आयुष्याभिवृद्धिरस्तमे अस्य सेमानस्यादेः हस्तानक्षत्रादियुक्तस्यादे ब्रुवादेः ब्रह्मो देवानां ब्राह्मणः अचिन्त्यादे परमदशब्रह्माणस्यादेः आश्वब्रह्माणस्यादेः दिक्पातादो ब्रह्मणः आयुष्याभिवृद्धिरस्तमे चन्द्राम् आमेषाभां सूर्याभां रेमेश्वरेः आदोषन्नो देवीन्द्रभेष्ट्यः सा नो मोर्जन्दुहानादेः ब्रह्मणो आं देवानां ब्रह्मणे आयुष्यामि बुद्धिरस्तमेनादेः गुणन्तमां पुण्ड्रों ब्रह्मणः देवेभ्याजन्मादमर्यः देवानां पुरोहितः परिज्ञानादे ज्ञानस्पतिः एको आविर्भवन्ति नां सुकल्पमग्नेना देवस्तः मयोमसनः त्वं मे मन्या भुवस्वदाजः यो इन्द्रस्याग्रमो देवानां प्रवदेः इन्द्रस्याग्रमो देवानां प्रवदेः देवानां ब्रह्मणः इन्द्राणे यस्य वोः श्रुतं चरितः तानि इन्द्राणे बृहस्पतस्यादेवो इन्द्रस्याग्रमो देवतः यत्रेवादो ब्राह्मणो सस्त्रियः कामं यदा ददे नादे ब्रह्मणो देवानां ब्रह्मणस्पतः आयुष्यन्तं वेरमन्ते नादे बलो राजाः